Chapter 2, Sloka 33. अत चेत्त्वमिमं धर्म्यम्, अत चेत्त्वमिमं धर्म्यम्, अत चेत्त्वमिमं धर्म्यम् संग्रामन्न करिष्यसि, संग्रामन्न करिष्यसि, संग्रामन्न करिष्यसि। अत चेत्त्वमिमं धर्म्यम् संग्रामन्न करिष्यसि, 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 अत चेत्त्वमिमं धर्म्यम् संग्रामन्न करिष्यसि। ततः स्वधर्मं कीर्तिं च, ततः स्वधर्मं कीर्तिं च, ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि, हित्वा पापमवाप्स्यसि, हित्वा पापमवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि, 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 ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अत चेत्त्वमिमं धर्म्यं संग्रामन्न करिष्यसि, ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.